शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनश्लाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चूडामणिकृतविधुर्बलैकृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुमव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमतं मितेन वचसा सिद्धान्तमुक्तावलीकूढार्थान् स्तनुते यथामति महादेवः परेषां मुदे। तर्हि इदानीं जातिशक्तिवादः प्रसंगात् परमतनिराकरणपूर्वकं स्वमते जात्यादिविशिष्टे शक्तिं व्यवस्थापयितुं मीमांसकपदमाः जाता वेवेति। तत्र जात्याकृतव्यक्तयस्तु पदार्थः इति सूत्रेण पदार्थः इति एकवचनेन प्रयुक्तं, जात्याकृतव्यक्तयः इति बहुवचने प्रयुक्तम्। अतः जात्याकृतव्यक्तिषु त्रिष्वपि एका एव शक्तिः पदस्य स्वीक्रियते इति तत्र सूचितम्। अयं न्यायसिद्धान्तः यत् जातौ जातविशिष्टव्यक्तौ आकृतौ अवयवसंस्थानरूपात्मकाकृतौ त्रिष्वपि एका एव पदस्य शक्तिः स्वीक्रियते इति। मीमांसकानां मते तु जातावेव शक्तिः इति। तत् पूर्वमुक्तं यत् जातावेव शक्तिः व्यक्तौ न तु व्यक्तौ लाघवादप्यस्ति आनन्त्यं व्यभिचारं च तैः प्रदर्श्यते। जातिविशिष्टे शक्तिस्वीकारे जातावपि शक्तिग्रहस्य आवश्यकता न नागृहीत विशेषणन्यायात् तथा च जातावेव शक्तिः लाघवात्। नाम यदि व्यक्तौ शक्तिरित्युच्यते व्यक्तिर्नामका इत्युक्तौ जातिविशिष्टा व्यक्तिः, जात्याश्रयः व्यक्तिः इति। तर्हि यदि व्यक्तौ शक्तिश्चेत् विशिष्टे शक्तौ विशेषणेऽपि शक्तिः, तर्हि विशेषणेऽपि शक्तिः स्वीकार्या एव। अनन्तरं किमुच्यते जातविशिष्टे नाम व्यक्तौ शक्तिस्वीकारे जातावपि शक्तिग्रहस्य आवश्यकता अस्ति। परं नागृहीतविशेषणन्यायेन नागृहीणविशेषणन्यायात् जातावेव शक्तिर्भवतु लाघवात्। नागृहीतविशेषणन्यायो नाम कः इति चेत् विशेष्यं न अभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति। अभिधा नाम पदशक्तिः, अभिधा नाम पदस्य शक्तिः, सा विशेषणे क्षीणशक्तिः भवति। अतः न विशेष्यं गच्छेत्, न विशेष्यं गच्छेत्, न विशेष्यं प्राप्नोति। न विशेष्यं प्राप्नोति नाम जातिम् आरभ्यैव नाम जातिद्वारा विशेष्यं प्रति गन्तव्यं, व्यक्ति प्रति गन्तव्यं। किन्तु इयं शक्तिः जातावेव क्षीणशक्तिर्भवति। क्षीणशक्तिर्नाम सामर्थ्यं। तर्हि क्षीणशक्तिर्भवति इति कृत्वा व्यक्तिपर्यन्तं नैव गच्छति, विशेष्यं न अभिधा गच्छेत्, न प्राप्नोति, विशेष्यपर्यन्तं न प्राप्नोति। क्षीणशक्तिः विशेषणे, किमर्थं विशेषणे एव इयम् अभिधा क्षीणशक्तिर्भवति, अस्याः सामर्थ्यं विशेषणे एव गच्छति। क्षीणशक्तिविशेषणे इत्यनन्तरं यतः, यतः क्षीणशक्तिः विशेषणे, यतः अभिधा विशेषणे क्षीणशक्तिर्भवति अतः विशेष्यं न गच्छेत् इति उक्तम्। तर्हि तन्न्यायेन किमस्ति, विशेषणं प्राप्यैव विशेष्यं प्राप्तव्यं शक्तिः। तर्हि विशेषणे एव सा स्वसामर्थ्यं, सा तस्याः सामर्थ्यं नश्यति। अतः विशेष्यपर्यन्तं गन्तुं न शक्नोति, विशेष्यपर्यन्तं न गन्तुं शक्नोति इत्यस्य अभिप्रायः कः, विशेष्ये शक्तिर्नास्ति इति अभिप्रायः इति भावः। विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति भावः। यस्यां कस्याञ्चित् व्यक्तौ शक्तिः सर्वासु वेद विकल्प्य आद्ये दोषमाह, नाम व्यभिचारात् आनन्त्याच्च इति दोषद्वयम् उक्तं मूले। व्यभिचारात् आनन्त्याच्च नाम इदं तेषां मतं मीमांसकानां, व्यभिचारात् आनन्त्याच्च व्यक्तौ न शक्तिः। तत्र किं सर्वासु व्यक्तिषु शक्तिर्वा उत एकस्यां व्यक्तौ वा शक्तिः इति तत्र विकल्प्य दूषणं भवति। कस्याञ्चित् व्यक्तौ शक्तिश्चेत् व्यभिचारः प्रथमदोषः। यदि कस्याञ्चित् एकस्यां व्यक्तौ व्यभिचारश्चेत् शक्तिश्चेत् व्यभिचारः नाम किं, घटपदस्य एतत् घटे घटव्यक्तावेव शक्तिः,
इति स्वीक्रियते चेत् व्यभिचाररूपदोषः। कः व्यभिचारः? यस्यां घटव्यक्तौ शक्तिर्न स्यात् तद्घटस्यापि भानेन व्यभिचारः। शक्तिं विनापि तस्य पदार्थस्य नाम इदानीं घटः इति घटशब्दप्रयोगे सति एतद् घटः एव तत्र किं शाब्दबोधे विषयो भवति वा? यः कश्चित् घटो भवति तर्हि यस्याङ्गस्याञ्चित् घटव्यक्तौ शक्तिरस्ति वा इत्युक्तौ नास्ति। तर्हि यस्यां व्यक्तौ शक्तिर्नास्ति चेदपि सा व्यक्तिः शाब्दबोधे विषयः भवति चेत् कारणाभावेपि कार्योत्पत्त्या व्यतिरेकव्यभिचारः उच्यते। अगृहीतशक्तिकव्यक्तावपि यस्यां व्यक्तौ शक्तिर्न गृहीता सा अगृहीतशक्तिका। अगृहीतशक्तिकव्यक्तावपि शाब्दबोधोदयेन नाम तादृशव्यक्तिविषयकशाब्दबोधः उपजायते इत्यतः तत्र शक्तिज्ञानाभावात् नाम तस्यां व्यक्तौ शक्तिर्नास्ति अतः तद्व्यक्तिविशेष्यकशक्तिज्ञानस्य अभावात् व्यभिचारः। कारणाभावे शक्तिज्ञानाभावेपि कार्योत्पत्त्या तत्र शाब्दबोधोत्पत्त्या व्यतिरेकव्यभिचारः। आनन्त्यं यदि सर्वासु व्यक्तिषु शक्तिः कल्प्यते तर्हि आनन्त्यं। घटव्यक्तयः कति इत्युक्तौ असङ्ख्याकाः, तर्हि सर्वत्रापि घटव्यक्तिषु शक्तिस्वीकारे आनन्त्यरूपः दोषः आनन्त्यात्। व्यक्तिभेदेन शक्तिभेदाच्च शक्त्यानन्त्यमिति भावः। तर्हि किं भवति? सर्वासु व्यक्तिषु शक्ति कल्पनीया। कति व्यक्तयः सन्ति इत्युक्तौ अनन्ताः व्यक्तयः। तर्हि अनन्ताः व्यक्तयश्चेत् अनन्तासु अनन्ताः शक्तयः व्यक्तिषु अनन्ताः शक्तयः कल्पनीयाः इति कृत्वा तत्रापि पुनः आनन्त्यं जातम्। आनन्त्याच्च व्यक्तिं विना जातिभानस्य असम्भवात् व्यक्तेरपि भानमिति केचित्। केचन किं वदन्ति इत्युक्तौ व्यक्तौ शक्तिर्नास्ति चेदपि व्यक्तिं विना जातेस्तु भानं न सम्भवति अतः व्यक्तिः अपि भासते इति केचित् वदन्ति। किन्तु इदं तथा सम्यक् नास्ति। किमर्थमित्युक्तौ तत्र गोत्वमुख्यविशेष्यकस्मरणं यत्र गोत्वमुख्यविशेष्यकस्मरणं तत्र व्यक्तिं विनापि जातिभानं सम्भवति। गोत्वमुख्यविशेष्यकस्मरणं यत्र तत्र व्यक्तिं विना जातिभानं सम्भवति वा न वा? सम्भवति। अतः मूले यदुक्तं व्यक्तिं विना जातिभानस्य असम्भवादिति तत् वस्तुगत्या न सम्यक् भाति। एवं व्यक्तिभासकसामग्री मन्तरेण शाब्दबोधे व्यक्तिभान असम्भवाच्च इत्यतः तद्ग्रन्थं याचष्टे जातीति। इदं रामरुद्र्यामस्ति। इदं तत्र पूरकत्वेन नाम असम्भवात् इति यदुक्तं तस्य व्याख्यानं दिनकर्यां किमुक्तं? जातिभासकसामग्र्याः एव व्यक्तिभासकत्वादिति भावः। जातिभासकसामग्री व्यक्तिभासिका कथं भवति इत्युक्तौ इदमेव कथमिति चेत् उच्यते व्यक्तिविशेष्यकजातिप्रकारकशाब्दबोधे जातिविषयकशक्तिज्ञानत्वेन हेतुत्वं। नाम इदानीं व्यक्तिप्रकारकशाब्दबोधो वा भवतु जातिप्रकारकशाब्दबोधः वा भवतु जातिविशेषकशाब्दबोधो वा भवतु उभयत्र जातिविषयकशक्तिज्ञानं कारणम्। एकत्र प्रकारतया भाति अपरत्र विशेषतया भाति। अतः जातिभासकसामग्र्याः एव व्यक्तिभासकत्वं वक्तुं शक्यते। अवगतं वा न वा? जातिभासकसामग्री नाम का? जातिभासकत्वं नाम किं? जातेः विषयता प्रयोजकम्। जातिभासका सामग्री का भवेत्? जातिविशेष्यक प्रकारकं वा शक्तिज्ञानम्। तेनैव व्यक्तेः अपि भानं सम्भवति। कथं सम्भवति इति चेत् व्यक्तिभानं नाम किं? व्यक्तिविशेष्यकशाब्दबोधः। तत्र व्यक्तिः विषयः भवति चेत् जातिर्विषयो भवति वा न वा इत्युक्तौ जातिर्विषयः भवति। तर्हि व्यक्तिविषयकशाब्दबोधेऽपि जातिः विषयः, जातिविशेष्यकबोधेऽपि जातिर्विषयः। उभयत्र एक कारणत्वं तु जातिविषयकशक्तिज्ञानत्वेनैव भवति। यतः शक्तिज्ञानपदार्थोपस्थितिशाब्दबोधानां समानविषयकत्वम् अपेक्षते। तर्हि किं क्रियते? जातिभासकसामग्री नाम का? जातिविषयकशक्तिज्ञानम्।
निर्विकल्पकं न इदमेव स्वीकरोतु जातिविषयकं शक्तिज्ञानं तत्सर्वम् इदानीं नोच्यते जातिः स्वरूपतः अपि भातुं शक्नोति खलु जात्यखण्डोपाध्यतिरिक्तस्यैव पदार्थस्य स्वरूपतः भानं न सम्भवति तर्हि जातिविषयकशक्तिज्ञानत्वेन कारणत्वम् इदं च ज्ञानं व्यक्तिविषयकशाब्दबोधं प्रति कारणं भवति जातिविषयकशाब्दबोधं प्रत्यपि कारणं भवति अतः जातिभासकसामग्र्याः एव व्यक्तिभासकत्वमपि सम्भवति तत् कथम् इति चेत् इत्थं किं व्यक्तिविशेष्यकजातिप्रकारकशाब्दबोधे जातिविषयकशक्तिज्ञानत्वेन हेतुः अतः उक्तं पश्यतु जातिविषयकत्वेन इत्युक्तं जातिप्रकारकत्वेन वा जातिविशेष्यकत्वेन वा इति नोक्तम् व्यक्ति जाति विषयक प्रकारकत्वेन शक्तिज्ञानत्वेन जाति विषयक शक्तिज्ञानत्वेन हेतुत्वात् इति तर्हि पुनः आशंका न च तादृशबोधे व्यक्ति शक्तिज्ञानत्वेन हेतुत्वम् अभ्यु उपगम्य व्यक्तावेव शक्तिः किं न स्वी नाङ्गीक्रियते इति वाच्यं तथा सति उक्तानन्त्यादिदोषप्रसङ्गात् तर्हि किं वदति व्यक्तिविशेष्यक उक्तशाब्दबोध नाम व्यक्तिविशेष्यक जातिप्रकारकशाब्दबोधे व्यक्तिविषयकशक्तिज्ञानत्वेन हेतुत्वं स्वीकरोतु व्यक्तिविशेष्यक जातिप्रकारकशाब्दबोधे व्यक्तिविशेष्यकशक्तिज्ञानत्वेन हेतुत्वं स्वीकृत्य व्यक्तावपि शक्तिरङ्गीक्रियताम् किमर्थं व्यक्तिविशेष्यकजातिप्रकारकशाब्दबोधे अपि जातिविषयकशक्तिज्ञानत्वेन कारणत्वम् अङ्गीक्रियते इति चेत् यदि व्यक्तिविशेष्यक शक्तिज्ञानत्वेन कारणत्वं स्वीक्रियते तर्हि उक्तमेव खलु व्यक्तयः अनन्ताः अतः व्यक्तिषु अनन्तासु व्यक्तिषु अनन्तशक्तिकल्पनया अनन्त्यरूपदोषस्तु उक्तः एव अतः एवं मास्तु जातावेव शक्तिर्भवतु व्यक्तिविशेष्यकबोधो वा जातिविशेष्यकबोधो वा जातिविषयकशक्तिज्ञानत्वेनैव कारणत्वम् अङ्गीक्रियते इति न कश्चित् दोषः इति तेषां मतम् इति मीमांसकानां मतम् तन्न शक्तिं विना व्यक्तिभानानुपपत्तेः यदि व्यक्तौ शक्तिर्न स्यात् तर्हि व्यक्तेः शाब्दबोधे विषयत्वं न स्यात् इत्युक्तम् शक्तिं विनेति पदजन्यपदार्थोपस्थितेः शाब्दबोधं प्रति हेतुतया व्यक्तिशक्तिं विना तद्भान अनिर्वाहादिति भावः इदम् अवगतं पदजन्यपदार्थोपस्थितेः तत्र शाब्दबोधं प्रति हेतुत्वं यदि पदजन्य व्यक्तिविषयक पदार्थोपस्थितिर्न स्यात् तर्हि व्यक्तिविषयकशाब्दबोधो न स्यात् तर्हि किं विषयकः पदार्थोपस्थितौ कः विषयः भवति इति किं निर्णयति नाम तत्र गमकं किं शक्तिरेव गमकम् अन्यथा किं स्यात् पदस्य यत्र शक्तिर्न स्यात् नास्ति सोऽपि पदार्थः उपस्थितौ विषयः स्यात् तर्हि घटपदात् पटस्याप्युपस्थितिः स्यात् अतः किं वक्तव्यं यस्मिन् पदार्थे शक्तिरस्ति पदस्य तस्यैव पदार्थस्य तज्ज्ञानसहकारेण उपस्थितौ अपि विषयत्वं यस्य पदज्ञानेन शक्तिज्ञानसहकृत पदज्ञानेन पदजन्यपदार्थोपस्थितौ विषयत्वं तस्यैव पदार्थस्य शाब्दबोधे विषयत्वम् इति नियमः कर्तव्यः यदि व्यक्तौ शक्तिर्न स्यात् तर्हि व्यक्तेः पदजन्यपदार्थोपस्थितौ अभावेन शाब्दबोधेपि विषयत्वं न स्यात् अतः व्यक्तौ अपि शक्तिः स्वीकार्या न च व्यक्तौ लक्षणा इति वक्तुं न शक्यते तावतैव वृत्त्या पदजन्यपदार्थोपस्थितेः निर्वाहादिति तावतैव वृत्त्या पदजन्यपदार्थोपस्थितेर्निर्वाहात् इति भावः तर्हि पूर्वक्षिणाम् आशयः कः इत्युक्ते तर्हि भवतु लक्षणां स्वीकरोतु शक्तिस्तु जातौ भवतु लक्षणा तु व्यक्तौ तर्हि पूर्वोक्तः कार्यकारणभावः इत्युक्तौ तथा नास्ति वृत्त्या पदजन्यपदार्थोपस्थितिः पदजन्यपदार्थोपस्थितिः शाब्दबोधे हेतुः इति सम्यक् किन्तु पदजन्यपदार्थोपस्थितिः कया शक्त्या वा वृत्त्या वा इत्युक्तौ शक्तिलक्षणा अन्यतरेण तर्हि किं वृत्त्या पदजन्यपदार्थोपस्थितिः शाब्दबोधे कारणं लक्षणया तु व्यक्तेः शक्त्या तु जातेः इति एतावदेव व्यक्तेः अपि शाब्दबोधे भानं सम्भवति खलु अतः व्यक्तौ लक्षणा भवतु इति पूर्वपक्षिणः अभिप्रायः व्यक्तौ लक्षणा न च व्यक्तौ लक्षणा अनुपपत्तिप्रतिसन्धानं विना अपि व्यक्तेर्बोधात् इति समाधानम् अनुपपत्तिप्रतिसन्धानं विना तत् किम् उच्यते गामानय इत्यादौ गोत्वजातेः आनयन अन्वय अनुपपत्त्या गोपदस्य गविलक्षणा स्वीकारेपि नाम सम्यक् तत्र अन्वयानुपपत्तिः लक्षणाबीजम् इति स्वीकृत्य किमुच्यते सम्यक्
लक्षणया निर्वाहः इति सम्यगस्ति। कुत्र सम्भवति? गामानय इत्युक्तम्। यदि गोपदस्य गोत्वे एव शक्तिः तर्हि गोत्वस्य आनयनकर्मत्वं न सम्भवति इति अनुपपत्तिप्रतिसन्धानेन पदार्थ अन्वयानुपपत्त्या तत्र लक्षणां स्वीकृत्य व्यक्तौ गोपदस्य गोत्वे शक्तिः गोव्यक्तौ च लक्षणा इति वृत्त्या पदजन्यपदार्थोपस्थितिः भवति गोव्यक्तेः। अतः तस्य शाब्दबोधे लक्षणया भानं सम्भवति इति यद्यप्युपपन्नं तथापि लक्षणा स्वीकारेपि गौरस्ति गौरस्ति इत्यस्ति। तत्र गोत्वम् अस्ति, भवनकर्म कर्तृत्वं गोत्वस्य सम्भवति। तर्हि गौरस्ति इत्यादौ गोत्वजातेः अस्तित्वाद्यन्वय अनुपपत्तेः अन्वयोपपत्तेः स्यात्। लक्षणाबीजस्य अभावेन अन्वयोपपत्तेः स्यात्। तत्रापि तथैव अस्ति वा? अनुपपत्ति प्रतिसंधानं विना इत्येव उक्तं खलु मूलेपि। लक्षण तदेव अन्त्यतो गत्वा तदेव लक्षणाबीजस्य अभावेन नाम अन्वयानुपपत्तिरूपलक्षणाबीजस्य अभावेन स्वीकर्तुम् अशक्यत्वात्। तत्र लक्षणा किं स्वीकृत्य अन्वयानुपपत्तिप्रतिसन्धानं विनापि व्यक्तेर्भानं तु अस्ति इत्यतः लक्षणया गोव्यक्तेः भानं सम्भवति इत्यपि न सम्यक् न स्वीकर्तुम् अशक्यत्वात् इति भावः। स्वमते पूर्वोक्तदोषमाशङ्क्य वारयेत न चेत्यादिना न पूर्वमुक्तम् आनन्त्याद् व्यभिचाराद् आनन्त्याच्च न सम्भवति व्यक्तौ लक्षणा इति चेत् न च व्यक्तिशक्ताव आनन्त्यं। किमर्थं? सकलव्यक्तौ एकशक्त्यङ्गीकारात् एकस्याः एव शक्तेरङ्गीकारात् इति समाधानम्। अतः नानाव्यक्तिषु नानाशक्तिकल्पनाद् आनन्त्यम् इत्युक्तं। नानाव्यक्तिषु एका एव शक्तिः कल्प्यते। किमर्थम् एका शक्तिः? शक्तिर्नामका ईश्वरेच्छा। तर्हि ईश्वरेच्छारूपायाः तस्याः एकत्वात् गोपदं गोपदात् गोत्वविशिष्टो बोद्धव्यः इति ईश्वरेच्छा एका एव इति कृत्वा एका एव शक्तिः सकलासु गोव्यक्तिषु अङ्गीक्रियते इति न कश्चित् दोषः। न च अननुगमः। अननुगमः व्यक्तीनाम् आनन्त्यात् अनुगमः न सम्भवति। अननुगताः खलु इति चेत् गोत्वादेरेव अनुगमकत्वात्। गोत्वमेव तत्र अस्ति। गोव्यक्तीनाम् अननुगतया विषयतासम्बन्धेन शक्तिज्ञानकारणतायाम् अवच्छेदकत्व असम्भवः। नाम एकं तत्र कारणतावच्छेदकं वक्तुं न शक्यते। शक्तिज्ञानस्य किं विषयतासम्बन्धेन कारणतायाम् अवच्छेदकत्वम् एकस्य न सम्भवति। नाम शक्तिज्ञानं यदि कारणं स्यात् तर्हि शक्तिज्ञाननिष्ठा कारणता कारणतायाम् अवच्छेदकः विषयतासम्बन्धेन किं भवति? शक्तिज्ञाने यः विषयः सः भवति। अवगतं वा? इदानीं शक्तिज्ञाननिष्ठ कारणतायां समवायसम्बन्धेन अवच्छेदकं शक्तिज्ञानत्वं। विषयतासम्बन्धेन अवच्छेदकं किं भवति? विषयः। शक्तिज्ञाने यः विषयः सः भवति। इदानीं तेषाम् अननुगतत्वात् इति आशंका। नाम अननुगतत्वात् इति यदुक्तं मूले न च अननुगमः इति। कुत्र अननुगमः इति चेत् कारणता अवच्छेदकत्व अननुगमः। कारणतायाम् अवच्छेदकः यः धर्मः सः अनुगतः अपेक्षते। यदि शक्तिज्ञानत्वम् इति स्वीक्रियते चेत् सः अनुगतः धर्मः। शक्तिज्ञाननिष्ठ कारणतायां यदि शक्तिज्ञानत्वम् अवच्छेदकं तर्हि शक्यतावच्छेदक कारणतावच्छेदक अननुगमः इति नास्ति। नाम शाब्दबोधनिष्ठ कार्यतानिरूपित शक्तिज्ञाननिष्ठ कारणता अवच्छेदकस्य अननुगमात् यदि शक्यता कारणतावच्छेदकम् अननुगतं चेत् कारणता अननुगता खलु। अवच्छेदकस्य अननुगत्वे अवच्छिन्नस्यापि अननुगतत्वम्।
प्रकृते तु शक्तिज्ञानत्वं यदि स्वीक्रियते कारणतावच्छेदकं तदा अननुगमरूपदोषो नास्ति। तर्हि कथम् अननुगमः उक्तः इति चेत् विषयतासम्बन्धेन कारणतावच्छेदकं किम्? शक्तिज्ञाननिष्ठकारणतायां विषयतासम्बन्धेन अवच्छेदकं किं स्यात्? गोव्यक्तिः। यदि गवि अपि गोव्यक्तावपि स्वीक्रियते तर्हि गोव्यक्तिः, तर्हि गोव्यक्तीनाम् आनन्त्यात् अननुगमात् तर्हि कारणतायाः अपि अननुगमरूपदोषः सम्भवति आगच्छति चेत् तथा नास्ति। तेषाम् अनुगमकः गोत्वेन रूपेण ते सर्वेपि ताः सर्वाः गोव्यक्तयः अनुगताः इति कृत्वा तत्र अननुगमरूपदोषोऽपि नास्ति। गोत्वादेरेव तथा च गोशाब्दबोधे गोत्वविशिष्टविषयकशक्तिज्ञानत्वेन हेतुत्वात् नोक्तदोषः इति भावः। गोत्वविशिष्टविषयकशक्तिज्ञानत्वेन कारणत्वम् इति कृत्वा तत्र अन्त्यतो गत्वा यत्र क्वापि एकत्र अनुगमकधर्मः अपेक्षते कार्यकारणभावे। एकत्र कारणता अवच्छेदके भवतु अवच्छेदकस्य अवच्छेदकत्वे वा अवच्छेदकत्वे स्तरे वा भवतु, यत्र क्वापि एकत्र अनुगतः धर्मः भवति चेत् तद्विशिष्टं सर्वम् अनुगतम् एकमेव इति वक्तुं शक्यते। तथा च ननु सर्वत्र पदजन्यपदार्थोपस्थितेः हेतुत्वे मानाभावः। पूर्वं किमुक्तं? पदजन्यपदार्थोपस्थितेः स्थितित्वेन कारणत्वमस्ति। पदजन्यपदार्थोपस्थितेः यदि व्यक्तौ शक्तिर्न स्यात् तर्हि व्यक्तेः शाब्दबोधे भानं न स्यात् इत्यतः व्यक्तौ शक्तिकल्पना स्वीकार्या इत्युक्तं खलु। तर्हि तादृशकार्यकारणभावः न साधीयात्। किमर्थं? संसर्गः कथं भाति? संसर्गस्य किं पदार्थोपस्थितौ विषयत्वमस्ति वा? पदार्थानां मध्ये यः सम्बन्धः सः संसर्गः। प्रकारता विशेषता संसर्गता। तर्हि संसर्गः यः अस्ति सः किं पदजन्यपदार्थोपस्थितो पदज्ञानजन्यपदार्थोपस्थितो विषयः वा? न भवति। तर्हि कथमुच्यते? तथा च सर्वत्र पदजन्यपदार्थोपस्थितेः हेतुत्वे प्रमाणं किमपि नास्ति। किमर्थं? कथमन्यथा शाब्दबोधे संसर्गज्ञानं न चैवं पद अनुपस्थित घटादेरपि भानापत्तिरिति वाच्यं। यदि एवं रीत्या पद अनुपस्थितस्यापि संसर्गस्य शाब्दबोधे भानमस्ति इत्यतः पदज्ञानजन्यपदार्थोपस्थितेः कारणत्वमेव नास्ति इति उच्यते चेत् किं भवति? पद अनुपस्थाप्यस्यापि पदार्थस्य शाब्दबोधे भानं स्यात्। अतः अयं कार्यकारणभावः अपेक्षते। परं कथं वा तत्र संसर्गस्य भानं भवति? इति चेत् उच्यते तत्र किं? गोविशेष्यक गोत्वप्रकारक शाब्दबोधं प्रति गोत्वशक्तिज्ञानत्वेन हेतुत्वस्यैव उक्तत्वात् एतादृश अतिप्रसंग विरहात् इत्यतः आह किञ्चेति। तर्हि किं वक्तव्यं? गोविशेष्यक गोत्वप्रकारक शाब्द नाम तथा च किं जातं? यद्विषयक शाब्दबुद्धिं प्रति यद्विषयक शाब्दबोध सामान्ये तद्विषयक पदजन्य पदार्थो तद्विषयक पदजन्य उपस्थितित्वेन हेतुत्वम् इति न विषयः न कार्यकारणभावः। यद्विषयक शाब्दबोधः यद्विषयक शाब्दबोधः शाब्दबोधं प्रति तद्विषयक शाब्दबोधं प्रति तद्विषयक पदजन्य पदार्थोपस्थितित्वेन कारणत्वम् इति न। तद्विषयक शाब्दबुद्धिं प्रति इति नाम किं? तद्विषयक शाब्दबुद्धिं प्रति इत्यनेन प्रकार संसर्ग विशेष्य विषयक शाब्दबुद्धिं प्रति तद्विषयक पदजन्य पदार्थोपस्थितेः हेतुत्वम् इति न कार्यकारणभावः। नाम योजः पदार्थः शाब्दबोधे विषयो भवति स सर्वोऽपि पदार्थः पदज्ञानजन्य पदार्थोपस्थितो विषयः भवेत् इति न कार्यकारणभावः। यदि तथा स्वीक्रियते शाब्दबोधे संसर्गः विषयः, पदजन्य पदार्थोपस्थितो संसर्गः न विषयः। अतः यद्यद्विषयकः विषयकः शाब्दबोधः तद्विषयकः पदज्ञानजन्य पदार्थो विषयिणी पदज्ञानजन्य पदार्थोपस्थितिः इति न अपेक्षते। किन्तु गोविशेष्यक गोत्वप्रकारक शाब्दबुद्धिं प्रति गोत्व शक्तिज्ञानत्वेन हेतुत्वम् इति कार्यकारणभावः कल्प्यते। नाम इदानीं किं मीमांसकः किं वदति? पूर्वं किमुक्तं? गोव्यक्तेः भानं न स्यात् इत्युक्तं। किं? यदि गोत्वे एव शक्तिः स्यात्, जातावेव शक्तिः स्यात्, व्यक्तौ शक्तिर्न स्यात्, तर्हि किं स्यात्?
गोव्यक्तेः शाब्दबोधे भानं न स्यात् किमर्थं पदज्ञानजन्यपदार्थोपस्थितेः हेतुत्वम् इति कार्यकारणभावः अङ्गीकार्यः इति उक्तम्। अयं कार्यकारणभावः कुतः अङ्गीकार्यः? पद अनुपस्थाप्यस्य पदार्थस्य शाब्दबोधे भान वारणार्थम् इदं कर्तव्यं। घटपदात् पटविषयकशाब्दबोधवारणार्थम् एवं रीत्या कार्यकारणभावः अङ्गीकार्यः। किन्तु एवं रीत्या कार्यकारणभावः अङ्गीक्रियते चेत् किं व्यक्तौ शक्तिं विना व्यक्तिभानं न सम्भवति इत्यतः व्यक्तौ अपि शक्तिरङ्गीकार्या इति नैयायिकेन उक्तं समाधानतया। अतः जातावेव शक्तिर्न सम्भवति इत्युक्तम्। इदानीं पुनः मीमांसकानाम् किम् आक्षेपः इत्युक्तौ पदज्ञानजन्यपदार्थ नाम यद्यद्विषयकः शाब्दबोधः पदज्ञानजन्यपदार्थोपस्थितिः इति कार्यकारणभावः नास्ति। किमर्थं? संसर्गविषयकः शाब्दबोधो भवति किन्तु संसर्गविषयकपदज्ञानजन्यपदार्थोपस्थितिर्नास्ति। अतः सर्वथा अयं कार्यकारणभावः नापेक्षते इत्यपि न, किन्तु तत्र कश्चन नियमः कर्तव्यः। सः नियमः कथं क्रियते अस्माभिः? गोविशेष्यक गोत्वप्रकारक शाब्दबुद्धिं प्रति गोत्वविषयकशक्तिज्ञानत्वेन कारणत्वं गोत्वशक्तिज्ञानत्वेन कारणत्वम् इत्यङ्गीक्रियते। तर्हि इदानीं किं जातं? गोत्वे एव शक्तिः, गोव्यक्तौ शक्तिरिति नास्ति। गोत्वविषयकशक्तिज्ञानेन किं भवति? गोत्वप्रकारक गोविशेषकशाब्दबोधो भवति। अतः व्यक्तौ शक्तिं विनापि शाब्दबोधे व्यक्तेः भानम् इदानीम् उपपन्नम्। अतः क्लेशः नास्ति। अवगतम्? इत्यतः नाम किमपि नास्ति। अत्र किञ्च इति अपरः पक्षः आगतः खलु। किञ्च इति यदा आगतं पूर्वोक्त दोषः नाम पूर्वपक्षी खण्डने यत् उक्तं तत् निराकृतं कथञ्चित् पूर्वपक्षिणा। पूर्वपक्षी भवति मीमांसकः जातौ शक्तिरित्युक्तं। तस्य खण्डनं कथं कृतं? व्यक्तिभानासम्भवात् व्यक्तौ अपि शक्तिरङ्गीकार्या इत्युक्तम्। इदानीं पूर्वपक्षिणा किं क्रियते? व्यक्तौ शक्तिं विनापि व्यक्तिभानं सम्भवति। कथम्? एवं रीत्या विशिष्य कार्यकारणभावः अङ्गीकार्यः। किमर्थम् अङ्गीकार्यः? संसर्गे शक्तिं विनापि संसर्गः शाब्दबोधे विषयो भवति वा न वा? अतः तादृशदोषः अस्ति। अनन्तरं यदि सर्वथा पदजन्यपदार्थोपस्थितेः कारणत्वं नाङ्गीक्रियते चेत् अन्यः क्लेशः अस्ति। घटपदात् पटविषयकशाब्दबोधो स्यात्। अतः नियमनं कर्तव्यं। शक्तिज्ञानस्य कारणत्वे किञ्चित् नियमनं कर्तव्यं। तत् कथं क्रियते? गोत्वप्रकारक गोविशेषकशाब्दबुद्धिं प्रति गोत्वशक्तिज्ञानत्वेन कारणत्वम् इति क्रियते। तर्हि किं जातम् इदानीं? व्यक्तौ शक्तिं विनापि व्यक्तेः भानं सम्भवति। अतः शाब्दबोधे व्यक्तिभानोपपत्त्यर्थं व्यक्तौ शक्तिरङ्गीकार्या इति नापेक्षितम्। इति चेत् किञ्च इति उच्यते। गौः शक्येति शक्तिग्रहः यदि तदा व्यक्तौ शक्तिः, यदि तु गोत्वं शक्यमिति शक्तिग्रहः तदा गोत्वप्रकारकपदार्थस्मरणं शाब्दबोधश्च न स्यात्। समानप्रकारकत्वेन शक्तिज्ञानपदार्थस्मरणं शाब्दबोधं प्रति च हेतुत्वात्। यदि गोत्वे शक्तिरित्युच्यते, यदि इदानीं व्यक्तौ शक्तिश्चेत् कथं भवति शक्तिज्ञानं? गौः शक्या इति भवति। तर्हि गौः शक्या इति भवति चेत् पदार्थोपस्थितौ गौः अपि विषयः भवति, शाब्दबोधे च विषयः भवति। यदि व्यक्तौ जातौ एव शक्तिः स्वीक्रियते तदा शक्तिज्ञानं कितं भवति? गोत्वं शक्यम्। यदि गोत्वं शक्यमिति शक्तिज्ञानं पदार्थोपस्थितिः कथं गोविषयकं भवति? तदपि गोत्वविषयकमेव स्यात्। तर्हि गोत्वविषयकपदार्थोपस्थित्या कथं वा गोविशेष्यकशाब्दबोधः स्यात्? शक्तिज्ञानपदार्थोपस्थितशाब्दबोधानां समानविषयकत्वे एव कार्यकारणभावः। इदानीम् अतः व्यक्तौ शक्तिरङ्गीकार्या तदुच्यते। किञ्चेति तदा व्यक्तौ शक्तिरिति गौः शक्या इति विशिष्टज्ञानं प्रमात्मकमेव तन्मते अन्यथाख्यात्यभावात् प्रमायाश्च वस्तुसाधकत्वादिति भावः। नाम इदं वदति एवमस्ति खलु। मीमांसकानां मते अन्यथाख्यातिरिति किमपि नास्ति, भ्रमात्मकं ज्ञानं नास्ति। तर्हि गौः शक्या इति ज्ञानं प्रमात्मकं, प्रमात्मकशक्तिज्ञानेन तच्च वस्तुसाधकं भवत्येव।
समानविषयकत्वेनेति ईदृशशक्तिज्ञानस्य गोत्वप्रकारकत्व अभावेन गामानेत्यादौ गोत्वप्रकारकस्मरणशाब्दबोधानुपत्तिरित्यर्थः। ईदृशशक्तिज्ञानस्य नाम गोत्वं शक्यम् इति शक्तिज्ञानस्य गोत्वं शक्यम् इति शक्तिज्ञानस्य गोत्वप्रकारकशाब्दबोधं प्रति कारणत्वं सम्भवति वा? गोत्वविशेषकशाब्दबोधं प्रत्यपि कारणत्वं स्यात्। किमर्थं? शक्तिज्ञान पदार्थोपस्थिति शाब्दबोधानां समान विषयकत्वे एव कार्यकारणभावः। तर्हि गोत्वप्रकारकत्व अभावेन ईदृशशक्तिज्ञानस्य नाम गोत्वं शक्यम् इति शक्तिज्ञानस्य गोत्वप्रकारकत्व अभावेन गामाने इत्यादौ गोत्वप्रकारकस्मरण शाब्दबोधानुपत्तिरित्यर्थः जातम्। यानी वयं किं वदति इतोपि किञ्चित् गत्वा अग्रे न च गोपदं गोत्वे शक्तम् किं गोपदं गोत्वे शक्तम् अत्र किं प्रकारः? न प्रकारतया गोत्वं भाति वा न वा? गोत्वे गोपदं प्रथमान्तं यद् भवति तद् विशेष्यं भवति खलु, अतः प्रकारतया गोत्वम् अस्ति वा न वा? तर्हि इदं ज्ञानं गोत्वप्रकारकं ज्ञानं। किं तर्हि किं जातं? भवता पूर्वं किमुक्तं? गोत्वं शक्यम् इति शक्तिज्ञानं स्वीकृत्य गोत्वं विशेष्यतया तत्र शक्तिज्ञाने भाति, पदार्थोपस्थितौ कथं वा प्रकारतया भायात् इत्युक्तं। मया इदानीं गोपदं गोत्वे शक्तम् इति शक्तिज्ञानं स्वीक्रियते, छलं किमपि नास्ति। गोपदं गोत्वे शक्तं, तर्हि गोत्वं प्रकारतया अस्ति, तर्हि इदं शक्तिज्ञानं किं रूपं? गोत्वप्रकारकं शक्तिज्ञानम्। अतः गोत्वप्रकारकशक्तिज्ञानात् गोत्वप्रकारकस्मरण गोत्वप्रकारकशाब्दबोधः इति शाब्दबोधो भवतः। अवगतं वा? इति तस्य प्रश्नः। न च गोपदं गोत्वे शक्तम् इत्येतादृशशक्तिग्रहस्यैव शाब्दबोधे हेतुत्वात् तस्य च शक्त्यंशे गोत्वप्रकारकत्वात्। गोत्वे शक्तम् इत्यस्ति, शक्तं नाम शक्तिविशिष्टं। तर्हि शक्तिपदार्थनिष्ठ विशेष्यता निरूपित प्रकारता गोत्वे अस्ति। शक्त्यंशे गोत्वस्य प्रकारत्वात् न प्रकारकत्वात् न तत्प्रकारकशाब्दबोधानुपपत्तिः। गोत्वप्रकारकशाब्दबोधानुपपत्तिर्नास्ति। त्वया तु गोत्वं शक्यम् इति स्वीक्रियते चेत् क्लेशः। मया तु उच्यते गोत्वं शक्यम् इति शक्तिज्ञानं न कारणं, किन्तु गोत्वे शक्तम् इति शक्तिज्ञानं कारणमिति अहं वदामि। अतः इदानीम् उपपन्नम्, अतः व्यक्तौ शक्तिज्ञानं शक्तिः इति नापेक्षते इति चेत् शक्तिग्रहे यदंशे गोत्वादिप्रकारकत्वं शाब्दबोधस्यापि तदंशे गोत्वादिप्रकारकत्वम् इत्येतादृश समानप्रकारकत्वस्य परमते सिद्धान्तित्वात्। अवगतम्? यदंशे गोत्वस्य प्रकारत्वं कस्मिन् अंशे अस्ति? शक्ति अंशे अस्ति। तर्हि शाब्दबोधेऽपि तदंशे, नाम अभिप्रायः कः? शाब्दबोधे कुत्र गोत्वं प्रकारतया भाति? गवि गोत्वं प्रकारतया भाति। गोविशेष्यक गोत्व प्रकारत्वं नाम गवांशे गोत्वं प्रकारतया भाति। शक्तिज्ञाने तु शक्त्यंशे गोत्वं प्रकारतया भाति। तर्हि शक्तिज्ञाने नाम शक्तिनिष्ठ विशेष्यता निरूपित गोत्वनिष्ठ प्रकारता निरूपक शक्तिज्ञानात् गोविशेष्यक गोत्वप्रकारक पदार्थोपस्थितिर्वा गोविशेष्यक गोत्वप्रकारक शाब्दबोधः वा न भवति। परं गोविशेष्यक गोनिष्ठ विशेष्यता निरूपित गोत्वनिष्ठ प्रकारक शक्तिज्ञानादेव तादृश पदार्थोपस्थितिः शाब्दबोधश्च भवति। अतः यदंशे गोत्वादि प्रकारकत्वं शाब्दबोधस्य अथवा शक्तिज्ञानस्य तदंशे गोत्वादि प्रकारकत्वं शाब्दबोधस्य तथा च समान प्रकारकत्वम् इत्यस्य अभिप्रायः कः इत्युक्तौ यन्निष्ठ विशेष्यता निरूपित यन्निष्ठ प्रकारता निरूपकं शक्तिज्ञानं तन्निष्ठ विशेष्यता निरूपित तन्निष्ठ प्रकारता निरूपिका एव पदार्थोपस्थितिः शाब्दबोधश्च। न तु अत्र यथा कथञ्चित् इतस्ततः कृत्वा वक्तुं शक्यते। अत एव अपूर्ववादेः अपूर्ववादे अपूर्वस्य पूर्वम् अनुपस्थितत्वात् कथं तत्र शक्तिग्रहः इत्याशङ्क्य कार्यत्वेन घटादिषु शक्तिग्रहात्
कार्यतया शाब्दबोधे अपूर्वभानम् इत्युक्तम् तदेव तत्र कथम् इत्युक्तौ तैः प्राभाकरैः कथम् उक्तम् इत्युक्तौ अपूर्ववादे नाम तत्र विधेः अपूर्वम् अर्थः विधिप्रत्ययस्य अपूर्वम् अर्थः इत्यत्र नाम इदं तत्त्वचिन्तामणौ इति मन्ये कुत्रचित् अयम् अंशः निरूपितः तत्र आख्यातस्य अपूर्वमर्थः इति किन्तु अपूर्वं नाम किं यत् पूर्वं न जातं तदपूर्वं तर्हि यत् न जातं तस्मिन् अर्थे कथं शक्तिः सम्भवति इति चेत् तत्र आदौ किम् उक्तम् आदौ अपूर्वत्वेन प्रसिद्धे घटादिषु कुत्रचित् शक्तिग्रहः शाब्दबोधे परम् अपूर्वत्वेन कार्यत्वेन घटादिषु शक्तिग्रहः अनन्तरं कार्यत्वेन अपूर्वे शाब्दबोधः अपूर्वविषयकशाब्दबोधः इति न सम्भवति तदेव उक्तम् अपूर्वस्य पूर्वम् अनुपस्थितत्वात् कथं तत्र शक्तिग्रहः अपूर्वं नामेव पूर्वम् अनुपस्थितं पूर्वम् अनुपस्थिते पदार्थे शक्तिग्रहः कथम् इति आशङ्क्य कार्यत्वेन घटादिषु शक्तिज्ञानात् नाम कार्यत्वनिष्ठप्रकारता निरूपित घटादिनिष्ठ विशेष्यता निरूपक शक्तिज्ञानात् कार्यत्वेन कार्यतया शाब्दबोधे अपूर्वभानम् अनुपपन्नमित्युक्तं तैः वस्तुगत्या नाम कार्यत्वेन नाम शक्तिज्ञाने तावत् घटः विशेष्यः कार्यत्वं प्रकारः शाब्दबोधे परम् अपूर्वं विशेष्यं कार्यत्वं प्रकारः इति तैः अनुपपन्नमित्युक्तं नाम अत्र तथा सति अग्रे वक्ष्यमाणस्य कार्यत्वावच्छिन्ने घटादेः शक्तिज्ञानात् कार्यत्वेन अपूर्वविषयकशाब्दबोधस्य अनुपपत्तेः इति मन्तव्यम् नाम इत्युक्तं तैः नाम इदं सर्वं तैः पराभाकरैः एवम् उक्तम् इति उच्यते तदग्रे गत्वा खण्ड्यते किं कार्यत्वेन पूर्वं घटादिषु शक्तिज्ञानं अनन्तरं कार्यत्वेन अपूर्वस्य शाब्दबोधः इत्युक्तम् शाब्दबोधस्तु अपूर्वत्वेन एव अपूर्वस्य कार्यत्वेन अपूर्वस्य शक्तिज्ञानं तावत् कार्यत्वेन घटस्य शाब्दबोधस्तावत् कार्यत्वेन अपूर्वस्य अपूर्वपदस्य शक्तिज्ञानं कार्यत्वेन घटादिषु भवति कथं सम्भवति इति तत्र उक्तम् अग्रे गत्वा किञ्चित् उच्यते तद् अग्रे भवतु इदम् एतावत्पर्यन्तं भवतु तर्हि अन्ततो गत्वा किमागतम् इत्युक्तौ यदंशे किं यस्य किं यदंशे यस्य शक्तिज्ञाने प्रकारत्वं तदंशे तस्यैव शाब्दबोधे पदार्थोपस्थितौ वा शाब्दबोधे वा प्रकारत्वम् इत्यङ्गीकर्तव्यं तथा च शक्ति प्रकारक जाति विषयक शक्तिज्ञानात् जाति व्यक्ति उभय विषयक शाब्दबोधो भवति इत्यादिकं तत्र वक्तुं नैव शक्यते अतः गोत्वप्रकारक गोविशेष्यक शक्ति शाब्दबोधश्चेत् तत्र गोत्वप्रकारक गोविशेष्यक शक्तिज्ञानादेव तादृश उपस्थितिः शाब्दबोधश्च सम्भवति एतादृश निर्वाहस्तु शक्तौ व्यक्तौ शक्तिं विना न सम्भवति इत्यतः व्यक्तौ शक्तिरङ्गीकार्या एव इत्यत्रैव इतोपि किञ्चित् अस्ति तदग्रे